ನಮಸ್ಕಾರ ವೀಕ್ಷಕರೇ ಇವತ್ತು ವರಮಹಾಲಕ್ಷ್ಮಿ ಪೂಜೆಗೆ ವರಮಹಾಲಕ್ಷ್ಮಿ ತಾಯಿನ ಹೆಂಗೆ ಅಲಂಕಾರ ಮಾಡ್ಕೋಬೇಕೋ ತೋರಿಸ್ತೀನಿ ಮನೆ ಮನೆಗೆ ಒಂದು ಪದ್ಧತಿ ಇರ್ತದ ನಮ್ಮ ಮನೆಯಲ್ಲಿ ಹೆಂಗೆ ಮಾಡ್ತೀನೋ ಅದು ಇವತ್ತು ತೋರಿಸ್ತೀನಿ ನಮ್ಮ ಮನೆಯಲ್ಲಿ ತೆಂಗಿನಕಾಯಿಗೆ ಮುಖಪವಾಡ ಹಿಟ್ಟು ಅರಿಶಿನ ಕಲಸಿ ದೇವ್ರನ್ನ ಅಲಂಕಾರ ಮಾಡ್ತೀವಿ ಸೀರೆಗೆ ಬದಲು ಕುಬ್ಸೆ ಕಣಲಿಂತ ಸೀರೆ ಅಲಂಕಾರ ಬರೋಂಗ ಮಾಡ್ತೀವಿ ಕುಬ್ಸೆ ಕಣ ಎಷ್ಟನ್ನು ಇಟ್ಕೊಬಂದು ಸೀರೆ ಮಾತ್ರ ಉಡ್ಸಲಿಕ್ಕೆ ಮನೆಯಲ್ಲಿ ಪದ್ಧತಿ ಇಲ್ಲ ಸೀರೆ ದೇವ್ರ ಮುಂದೆ ಇಟ್ಟು ತಾಂಬೂಲಕ್ಕೆ ಇಡ್ತೀವಿ ಮಿಕ್ಕಿದ್ದೆಲ್ಲ ಪೂಜೆ ವಿಧಾನ ಎಲ್ಲ ಅಲಂಕಾರ ಎಲ್ಲ ಒಂದು ಮಣಿ ಮೇಲೆ ಮಾಡಿ ಮತ್ತು ಬೇರೆ ಮಣಿ ಮೇಲೆ ದೇವ್ರಿಗೆ ಪೂಜೆಗೆ ಮಡಿಲಿಂತ ಬೇರೆ ಇಟ್ಕೊಂಡು ಪೂಜೆ ಮಾಡ್ಕೋತೀವಿ ಈಗ ವಿಡಿಯೋದಾಗ ಅಲಂಕಾರ ಎಲ್ಲ ಚಾನೆಲ್ದಾಗ ಅಪ್ಲೋಡ್ ಮಾಡಲಿಕ್ಕೆ ಮಾಡಿ ಅದಕ್ಕ ದುರ್ಗಾದೇವಿ ಮುಖಚಿತ್ರ ಮನೆಯಲ್ಲಿ ಇತ್ತು ಅದನ್ನ ಆ್ಯಡ್ ಮಾಡಿ ತೋರಿಸ್ತಾ ಇದ್ದೀನಿ ವಿಡಿಯೋ ಈಗ ಅಲಂಕಾರ ನೋಡಮು विज्ञान सम्पत् विचित्रवाग्भूतिकरी सनातनीम् विचित्र वाग्भूतिकरीं मनोहराम् अनन्त सौभाग्य भूतिकरीं हरिप्रियाम् समस्त भूतान्तर संस्थिता समस्त विश्वरूपे तन्नास्ति यत्त्वद्व्यतिरिक्त माम्यहं श्रीः दारिद्र्य गतमोपहन्त्री त्वत्पादपद्मं मयि सन्निहत्स्व दीनार्तिविच्छेदन हेतुभूतैः कृपा कटाक्षैरभिषिञ्च मां श्रीः अहम्ब प्रसीद करुणा सुधयात्र वृष्ट्या मां आलोकय प्रणत प्रणमाम्यहं श्रीः शान्त्यै नमोस्तु शरणागत रक्षणायै कान्त्यै नमोऽस्तु कमनीय गुणाश्रयायै शान्त्यै नमोस्तु दुरितक्षय कारणायै नमोस्तु, नमोस्तु धन शक्त्यै नमोस्तु शशिशेखर संस्कृतायै रत्यै नमोस्तु रजनीकर सोदरायै भक्त्यै नमोस्तु भवसागर तारकायै मत्यै नमोस्तु मधुसूदन वल्लभायै लक्ष्म्यै नमोस्तु शुभलक्षण लक्षितायै सिद्ध्यै नमोस्तु सुरसिद्ध सुपूजितायै धृत्यै नमोस्त्वमिद दुर्गदिग्भङ्गलायै गत्यै नमोस्तु वरसद्गतिदायिकायै देव्यै नमोस्तु दिवि देवगणार्चितायै भूत्यै नमोस्तु भुवनार्तिविनाशनायै दान्त्यै नमोस्तु धरणीधरवल्लभायै पुष्ट्यै नमोस्तु पुरुषोत्तमवल्लभायै सुतीव्रदारिद्र्यविदुःखहन्त्र्यै नमोऽस्तु ते सर्वभयापहन्त्र्यै श्री संस्थितायै नमो नमः सर्वविभूतिरायै जयतु जयतु लक्ष्मी जयतु जयतु पद्मा पद्म जयतु जयतु विद्या विष्णु जयतु जयतु सम्यक् सर्वसम्पत्करी श्रीः जयतु जयतु देवी देव जयतु जयतु भद्रा भार्गवी भाग्य रूपा जयतु जयतु नित्या निर्मल ज्ञान वेद्या जयतु जयतु भूतांतरस्था जयतु रम्या रम्यान गर्भारस्थ जयतु जयतु शुद्धा शुद्ध जामोदा जयतु जयतु कांता काी जयतु जयतु दुशांता शिखमा गच्छ सौम्ये यस्याह कलायाह तमलो धवाद्याह कृत्रश्च शकक प्रमुखश्च देवा जीवति सर्वेपि स शक्तयस्ते प्रभुत्वमाप्ता परमआयुषस्ते लीलेखानेदिले विधर्ममालिपिम विसृद्यांतरम त्वया विलिक्षितव्यमे तदिति तदन्तरदले स्फुटं कमलवासिनि श्रीलिमां समर्पय समुद्रिकां सकलभाग्य संसूचिकां दलिदं तिमिरम्भाले स्फुटं कमलवासिनि श्रियं समुद्र देहि सर्वसौभाग्यसूचिकां कलया ते यथा देवि जीवन्ति स च राजराः तथा सम्पत्करी लक्ष्मीः सर्वदा सम्प्रसीद मे यथा विष्णुर्ध्रुवे नित्यं स्वकलां सन्यवेशयत् तथैव स्वकलां लक्ष्मीं मयि सम्यक् समर्पय सर्वसौख्यप्रदे देवि भक्तानामभयप्रदे अचलां कुरु यत्नेन कलां मयि निवेशिताम् मुदास्तां मत्फाले परमपदलक्ष्मीस्फुटकला सदा वैकुण्ठश्रीर्निवसतु कला मेन यनय वसेत् सत्ये लोके मम वचसि लक्ष्मीर्वरकला श्रियश्वे तद्वीपे निवसतु कला मे स्वकरयोः तावन्नित्यं ममाङ्गेषु क्षीराब्धौ श्रीकला वसेत् सूर्याचन्द्रमसौ यावद्यावल्लक्ष्मीपतिश्रिया सर्वमङ्गल सम्पूर्णा सर्वैश्वर्य समन्विता श्रीर्महालक्ष्मीस्त्वत्कला मयि तिष्ठतु अज्ञानतिमिरं हन्तुं शुद्धज्ञानप्रकाशिका सर्वैश्वर्यप्रदामेस्तु त्वत्कला मयि संस्थिता अलक्ष्मी भरतु क्षिप्रं तमः वितनोतु मम संस्थिता ऐश्वर्यमङ्गलोत्पत्तिस्तत्कलायां निधीयते मयि तस्मात् कृतार्थोऽस्मि पात्रमस्मि स्थितेस्तव भवता वेष भाग्यार्हो भाग्यवानस्मि भार्गवी सत्प्रसादात् पवित्रोऽहं लोकमादर्नमोऽस्तु ते परं पदम् श्री भव सुप्रसन्ना मय्युतेन लक्ष्मी श्री लक्ष्मी समागच्छ ममा नारायणेन सह मां कृपा दृष्ट्यावलोकया सत्यलोकस्थिते लक्ष्मीस्त्वं ममागच्छ सन्निधिम् वासुदेवेन सहिता प्रसीद वरदा भव श्वेतद्वीप हिते देवी जगन्मात प्रसीदमे क्षीरामुधिस्थिते लक्ष्मी समागच्छ समाधवे द्वद कृपा दृष्टि सुधया सततम् मामविलोकय रत्नगर्भस्थिते लक्ष्मी परिपूर्णे हिरणमही समागच्छ समागच्छ स्थित्वा शुभ्रतो मम श्रीनाभम महालक्ष्मी निश्चला भव निर्मले प्रसन्ने कमले देवि प्रसन्न हृदया भव श्रीहरे श्रीमहाभूते त्वदन्तस्तं महानिधिं शीघ्रमुद्धृत्य पुरतः प्रदर्शय समर्पय वसुन्धरे श्रीवसुधे वसुधोऽग्नि कृपामयि त्वत्कुक्षिगदसर्वस्वं शीघ्रं मे संप्रदर्शय विष्णुप्रिये रत्नगर्भे समस्तफलदे शिवे भगत हेमा संशय दर्शय प्रजातगते लक्ष्मी पुरह न जाने परमं रूपं माधर्मे संप्रदर्शय आविर्भव मनोवेगा वत्स भीत काम गौरव रक्ष देवि शीघं समागच्छ धरणी गर्भसंस्थिते मातस्त्वद्भृत्य मृत्योहं मृगये त्वां कुतूहलात् उत्तिष्ठ जागृहि त्वं मां समुत्तिष्ठ सुजागृहि अक्षयान् हेमकलशान् कलशान् सुवर्णेन सुपूरितान् निक्षेपान् मे समाकृष्य समुद्धृत्य ममाकृतः समुन्नता समाधेहि धरान्तरात् मत्सन्निग्छ मदात कृपारा प्रसीद श्रेय सांदो लक्ष्मी नृत अत्रोप्य लक्ष्मी स्थिरा हिणमी सुस्थिरा संी प्रसिद वरदा आनीय तथा दर्शय अत्यक्षण सहसा द्वार संरक्ष मयि तिष्ठ तथा नित्यं यथेन्द्रादिषु तिष्ठसि अभयं कुरु मे देवि महालक्ष्मीर्नमोऽस्तु ते समागच्छ महालक्ष्मी शुद्धजाम्बूनदप्रभे प्रसीद पुरतः स्थित्वा रणतं मां विलोकय भासि यत्र यत्र हिरण्मयि तत्र तत्र स्थिता त्वं मे तव रूपं प्रदर्शय क्रीडन्ति बहुधा भूमौ परिपूर्ण कृपा मयि मम मूर्धनि ते हस्तम विलम्बितमर्पय भरद्भाग्योदये लक्ष्मीः समस्त पुरवासिनी प्रसीद मे महालक्ष्मीः परिपूर्ण मनोरथे अयोध्यादिषु सर्वेषु नगरेषु समास्थिते वैभवैर्विविधैर्युक्तैः समागच्छमुदान्विते समागच्छ समागच्छ करुणा सुस्थि विलासिनी नेत्रिधत्व महालक्ष्मी स्वी मस्तक करुणा धयाषिच स्थिरीकु सर्वगृहे लक्ष्मी समागच्छ स्थि शुपुर में प्रसाद न भय दरं मस्तके हस्तं मम त्वं कृपयार्पय सर्वराजगृहे लक्ष्मीस्त्वत्कला मयि तिष्ठतु आद्यादि प्रत्यक्षं कुरु मे रूपं रक्ष मां प्रसीदमे प्रसीद मे महालक्ष्मी सुप्रसीद महाशिवे अचला भव सम्प्रीत्या सुस्थिरा भव मद्गृहे यावत् तिष्ठन्ति वेदाश्च यावच्छन्द्र दिवाकरौ यावत् यावत तावत् कुरु, कुरु, कुरु मयि चान्द्रीकला यथा शुक्ले वर्धते सा दिने दिने तथा दया ते मय्येव वर्धतामभिवर्धताम् यथा वै कुण्ठनगरे यथा वै क्षीरसागरे तथा मद्भवने तिष्ठ स्थिरं श्रीविष्णुना सह योगिनां हृदये नित्यं यथा तिष्ठसि विष्णुना तथा मद्भवने तिष्ठ स्थिरं श्रीविष्णुना सह नारायणस्य हृदये भवति यथास्ते नारायणोऽपि तव हृत्कमले यथास्ते नारायणस्व्यमु तथा दौ षताली मि दया ज्ञान वृद्धि हृदय कुी सौभाग्य वृद्धि कुर मे गृह दयासुवृष्टि कुरतायिशर्ण वृष्टि कुर मे गृहश्री नाम त्यजेधाश्रित कलवल्लि सद्भचिताधे नु विश्वस्य मातर्भव सुप्रसन्ना गृहे कलत्रेषु च पुत्रवर्गे आद्यादिमाये त्वमजाण्डबीजम् त्वमेव साकार निराकृतिस्त्वम् त्वया धृताश्चा च भवाण्ड चरित्रं तव देवि विष्णोः ब्रह्म रुद्रादयो देवा वेदाश्चापि न शक्नुयुः महिमानन्तवस्तोतुं मन्दोहं शक्नुयाम् कथम् अम्ब सूक्ता सूक्तानि यानि च तानि स्वीकुरु सर्वज्ञे दयानुत्वेन सादरम् भवतीं शरणं गत्वा कृतार्थास्य पुरातनाः इति सञ्चिन्त्य मनसा त्वामहं शरणं व्रजे अनन्तानित्य स्वद्भक् यणाः इति वेत विद्वां शरणं व्रजे तव प्रतिज्ञामद्भक्ता नश्यन्तीत्यपि क्वचित् इति सञ्चिन्त्य सञ्चिन्त्य प्राणान् सन्धारयाम्यहम् त्वदधीनस्त्वहं मातस्त्वत्कृपा मयि विद्यते यावत् तावद्देहि दयानिधे क्षणमात्रं न शक्नोमि जीवितुं त्वत्कृपां विना न जीवन्ति ह जलजा जलं त्यक्त्वा जलग्रहाः यथा हि पुत्रवात्सल्याज्जननी प्रस्नुतस्तनि वत्संभवितमागत्य सम्प्रीणयति वत्सल यदि स्यान् तव पुत्रोऽहं माता त्वं यदि मामकी तया पयोधरस्तन्यसुधाभिरभिषिं च माम् मृत्यो न गुणलेशोऽपि मयि दोषैकमन्दिरे मांसूनां वृष्टिबिन्दूनां दोषाणाञ्च न मे मतिः क्वापि दयालूनां त्वमग्रणीः दयनीयो मदन्योऽस्ति तव कोत्र तव दयालुता आमयो वा न सृष्टश्चेदौषधस्य पृथोदयः कृपा मदक्रजा किं ते त्वहं किं वा तदग्रजः विचार्य देहि मे वित्तव देवि दयानिधे माता पिता त्वं गुरु सत्कतिश्रीः त्वमेव सञ्जीवनहेतुभूता अन्यन्न मन्ये जगदेकनाथे त्वमेव सर्वं मम देवि सत्ये आत्यालि लक्ष्मीर्भव सुप्रसन्ना विशुद्ध विज्ञान सुखैकदोध्री अज्ञानहन्त्री त्रिगुणातिरिक्ता प्रज्ञान नेत्री भव सुप्रसन्ना अशेष नवन्नवं स्पष्ट सुवाक्रदायिनी सु ममेह भव प्रसन्ना वदने च मे श्रीः समस्तसम्पत्सु विराजमाना समस्त भासमाना विष्णुप्रिये त्वं भव दीप्यमाना वा वदने प्रसन्ना सर्वप्रदर्शे सकलार्थदे त्वं प्रभासु लावण्यदया प्रदोध्री सुवर्णदे त्वं सुमुखी भव श्रीः हिरण्मयी मे नयने प्रसन्ना सर्वार्थदा सर्वजगत् सर्वेश्वरी सर्वभयापहन्त्री सर्वोन्नता त्वं सुमुखी भव श्रीः हिरण्मयी मे नयने प्रसन्ना समस्तविघ्नौघविनाशकारिणी समस्तभक्तोद्धरणे विचक्षणा अनन्तसौभाग्यसुखप्ररायिनी हिरण्मयी मे नयने प्रसन्ना देवि प्रसीदयनीयतमाय मह्यम् देवाधिनाथ भवदेव देवगणाभिवन्द्ये मातस्तथैव भव सन्निहिता दृशोर्मे प्रत्या समं मम मुखे भव सुप्रसन्ना मा वत्स भैरभयदानकरोऽर्पितस्ते मौलो मवेति मयि दीनदयानुकम्पे मातः समर्पय मुदा करुणा कटाक्षम् माङ्गल्यबीजमिहनस्य च जन्म मातः कटाक्ष का इह कामधुक्तव मनस्तु चिन्तामणिः परशुरतरुः भवेत्तव दया रसोमरसायलञ्च न्तव कला निधिर्मिविविध वाञ्छितार्थप्रदम् यथा रसस्पर्शनतो यसोऽपि सुवर्णतास्याकवले तथा ते कटाक्षसंस्पर्शनतो जनानाम् अमङ्गलानामपि मङ्गलत्वम् देहीति नास्तीति भीतो रमे त्वां शरणं प्रपन्नः अधः सदास्मिन्नभयप्रदात्वं सहैव पत्या मयि सन्निधेहि कल्पद्रुवेण मणिना सहिता सुनम्या श्रीस्ते कलामयी रसेन रसायनेन मम शिरः कर दृष्टिपाद स्पृष्टा सुवर्णवपुषस्थिर जङ्गमास्युः स्थिर धर्मपत्नी त्वमेव पत्या मयि सन्निधेः आद्यादिलक्ष्मीस्त्वदनुग्रहेण पदे पदे मे निधि दर्शनम् स्यात् आद्यादिलक्ष्मीहृदयम् पठेद्यः स राज्य लक्ष्मीमजलां लक्ष्मी तनोति महादरिद्रोऽपि भवेत् धनाढ्यः तदन्वये श्री स्थिरतां प्रयाति यस्य स्मरणमात्रेण तुष्टास्याभिष्णु वल्लभा तस्याभीष्टं ददत्याशुतं पालयति पुत्रवत् इदं रहस्यं हृदयं सर्वकामफलप्रदम् जपः पञ्च तु पुरश्चरणमुच्यते त्रिकालमेककालं वा नरो भक्तिसमन्वितः यः पठेत् शृणुया त्वा विजयाति परमां श्रियम् ಮಹಾಲಕ್ಷ್ಮೀ ಸಮಿ ಭಾರ್ಗವೇ ಪುತ್ರೋ ಜೀಪದ ಸ್ವಯಂ ನರೆನಾರೀ ಹೃದಯ ಮಂತ್ರಿ ಈ ವಿಡಿಯೋ ಇಷ್ಟೇ ವೀಕ್ಷಕರೇ ಇನ್ನು ಎರಡು ವಿಧಾನ ರೆಡಿಮೇಡ್ ಆಗಿ ಕೈ ದೇವರಿಗೆ ಕೈ ಅಲಂಕಾರ ದೇವರ ಪಾದ ಅಲಂಕಾರ ಕೂಡ ಮಾಡಿಕೊಬಂದು ಅದನ್ನು ಕೂಡ ಮಾಡ್ಬೋದು ಅದು ಕೂಡ ವೀಡಿಯೋ ಮಾಡ್ತೀನಿ ಸ್ವಲ್ಪ ಬ್ಯುಸಿಯಾಗಿ ವಿಡಿಯೋಸ್ ಅಪ್ಲೋಡ್ ಮಾಡಲಿಕ್ಕೆ ಆಗ್ತಾ ಇಲ್ಲ ಮತ್ತೊಂದು ವಿಡಿಯೋದಲ್ಲಿ ದೇವರ ಅಲಂಕಾರ ಎಲ್ಲ ಮತ್ತೆ ತೋರಿಸ್ತೀನಿ ಇವತ್ತಿಗೆ ಇಷ್ಟೇ ವೀಕ್ಷಕರೇ ವಿಡಿಯೋ ಮತ್ತೊಂದು ವಿಡಿಯೋದಲ್ಲಿ ಮತ್ತೆ ಕಲೆಮು ನಮಸ್ಕಾರ